श्चामररत्नराजखचितैश्च भावहैर्मण्डिते चित्रान्यैरभिचित्रशङ्खधवले प्रोद्भासिते स्वस्तिकैः मुक्ताजालविनम्रमण्डपयुतैर्वज्रैश्च सोपानकैः नानारत्नविनिर्मितैश्च कलशैरत्यन्तशोभावहम् माणिक्योज्ज्वलदेपदेप्तिखचितं लक्ष्मीविलासात्पदम् ध्यायेन्मण्टपमर्चनेषु कलशेष्वेवं विधं साधकः स्वामिन् सर्वजगन्नाथा यावत् पूजावसानकम् तावत् त्वं प्रीतिभावेनायन्त्रेऽस्मिन् कलशेऽस्मिन् सन्निधिं कुरु सजलगणसमापं भीमदंष्ट्रं त्रिनेत्रं भुजगदरमघोरं रक्तवस्त्राङ्गरागं परशुडमरुखड्गान् केटकं बाणचापौ त्रिशिखनरकपाले बिभ्रतं भावयामि अघोराय नमस्तभ्यङ्घोराघोरतराय च घोरमृत्युविनाशाय अघोराय नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इदं फलं मया देवा स्थापितं पुरतस्तव तेन मे सुफलावाप्तिर्भवेज्जन्मनि जन्मनि आवाहिष्यमाण अघोररुद्राय नमः दुर्गापरमेश्वर्यै नमः इदं पूर्णफलं समर्पयामि नमस्करोमि ಆ ಹಣ್ಣಿನ ತಟ್ಟೆಯನ್ನು ಅಲ್ಲಿಟ್ಟು ಒಂದು ದೀರ್ಘದಂಡ ನಮಸ್ಕಾರ ಮಾಡಿ.